फलं नास्ति तस्य। यद्यत् फलं व्यावर्त्यं यद्यत् इदानीम् अचिग्रहणं क्रियते चेत् अजादौ विभक्तौ इति अर्थः भवति। तर्हि तत्र विभक्तौ अजादित्वविशेषणं न सम्भवति, व्यावर्त्यं नास्ति। फलं किमपि नास्ति तदेव उच्यते। हलादिविभक्तेः कारणे किं फलं भवतु, हलादिविभक्तौ परतः नुमागमः भवतु, तेन दोषः कः? कोऽपि दोषः नास्ति। अतः शक्यते चेत् क्रियताम्, एवं क्रियताम्। भवतां यदि इदानीं चर्चा क्रियतां, कापि जिज्ञासा यदि अस्ति छात्रैरेव वक्तव्यं। माइक माइक अस्ति एकं, हाँ तदानीम् अस्माभिः दास्यते। एते अस्य प्रश्नः अस्ति, भवान् वदतु। तत्र माइक स्वीक्रियताम् किञ्चित्। सम्यक् प्रश्नः उपस्थापनीयः, सम्यक् उपस्थापनीयः। नमो नमः। मम प्रश्नः अस्ति, इकोचि विभक्तौ इत्यस्मिन् सूत्रे अचिग्रहणम् अस्ति। कथम्? अस्मिन् सूत्रे तु अचि इति पदस्य किमपि प्रयोजनं नास्ति, उत्तरार्थम् अस्ति। तथा च उक्तं कि अस्मिन् सूत्रे किञ्चित् प्रयोजनम् अस्ति। किं प्रयोजनं? तर्हि नलोमताङ्गस्य इति सूत्रस्य अनित्यत्वज्ञापनाय। तर्हि अत्र मया जिज्ञासा कृता यत् सूत्रेऽस्मिन् अचि इत्यस्य ग्रहणमेव अस्तु, अचि इत्यस्य ग्रहणमस्तु। अचि इति ग्रहणेन नलुमताङ्गस्य इति सूत्रस्य अनित्यत्वज्ञापनं मास्तु। तेन को दोषः? तेन को दोषः? प्रश्नः अवगतः? इदानीं कस् उत्तरं केन दास्यते? अत्र उत्तरं भवत्या दास्यते उत्तरं। ननुमताङ्गस्य इत्यस्य अनित्यत्वज्ञापनं मास्तु। नित्यं निषेधः भविष्यति प्रत्ययलोपे प्रत्ययलक्षणे। हेत्रपो इति रूपं न सिद्ध्यति। नाम ननुमताङ्गस्य इत्यस्य अनित्यत्वज्ञापनेन ह्रस्वस्य गुणः इति सम्बुद्धिप्रत्ययनिमित्तकः गुणः प्रवर्तते। यदि ननुमताङ्गस्य इत्यस्य अनित्यत्वज्ञापनं नास्ति चेत् तर्हि तत्र ह्रस्वस्य गुणः इति न प्रवर्तते, हेत्रपो इत्येव रूपं सिद्ध्यति। सम्यक् सम्यक् अवगतं वा? हेत्रपो इति रूपस्य सिद्धिः कथं स्यात्? यदि ननुमताङ्गस्य इति निषेधः अनित्यः न स्यात् तर्हि हेत्रपो इति रूपस्य नित्यः निषेधः क्रियेत, सर्वदा निषेधः क्रियेत। तथा सति प्रत्ययलोपे प्रत्ययलक्षणेन कदापि सुप्रत्ययपरकत्वं नैव लभ्यते। तत्र प्रत्ययपरकत्वं ह्रस्वस्य गुणः इत्यनेन सम्बुद्धौ परतः ह्रस्वान्तस्य अङ्गस्य गुणः विधीयते सम्बुद्धौ परतः। इदानीं सम्बुद्धेस्तु एङ्घ्रस्वात् सम्बुद्धे अथवा स्वमोर्नपुंसकात् इत्यनेन लुक् भविष्यति, स्वमोर्नपुंसकात् इत्यनेन लुक् भविष्यति। हेत्रपु इत्यत्र न सिद्ध्येत्। अनित्यत्वज्ञापनस्य तत् फलमस्ति। अन्य कोऽपि प्रश्नः यदि अस्ति, जिज्ञासा वर्तते, यत् किमपि वक्तुं किमपि वक्तव्यं, तूष्णीं न स्थातव्यं। स्वीक्रियतां माइक।
सादृश्य प्रतियोगितावच्छेदक व्यापके धर्मेण तत्र अर्थवत्वं स्वीक्रियते परञ्च तत्र वर्णत्वं अन्येपि शब्दत्वं शब्दत्वम् इत्यादि धर्माः अपि प्रतियोगितावच्छेदक प्रतियोगितावच्छेदकेन तत्र व्यापकीभूताः धर्माः सन्ति तत्र तेषां ग्रहणं कुतो न भवति? कुतो न केवलम् अर्थवदेव कथं भवति? अर्थवत्वम् इत्यस्यैव ग्रहणं कुतः उच्यताम्? समाधानम् अन्यैः केनापि कैश्चित् भवद्भिः तत्र दीयतां मैक्। अत्र यद्यपि अर्थवत्वात् भिन्नापि धर्माः भवितुं शक्नुवन्ति किन्तु संस्कारमूलकसंस्कारादेव अत्र अर्थवत्वमेव धर्मं गृह्यते अथवा भूयोनुग्रहन्यायेन। तदेव बहुलक्ष्यसंस्कारमूलक मूलकव्याख्यानम् इत्युक्ते भूयोनुग्रहन्यायः। पुनः तत्र अर्थवत्वस्य ग्रहणे अनुग्रहः बहूनां प्रातिपदिकसंज्ञा भवति। वर्णत्वं पदत्वं शब्दत्वम् एतत् सर्वं गृह्यते चेत् न भवति। लक्ष्यसंस्कारः अर्थवत्वेन रूपेण सादृश्यग्रहणे बहूनां लक्ष्याणां संस्कारः भवति। भवान् प्रमाणं भवति। सत्यं सत्यं। वदतु। वर्णत्वं भवतु, वर्णत्वं शब्दत्वं तथा नियमः नास्ति। धनघटकधकारे वर्णत्वमस्ति न वा? तत्र अर्थवत्वमस्ति। यत्र यत्र किम् उच्यते भवति? कयो व्याप्य व्यापकभावः? तेन तेन तथा इदानीं राम इति शब्दे अर्थवत्वमस्ति न वा? तत्र वर्णत्वमस्ति। राम इति शब्दे वर्णत्वमस्ति। राम इति शब्दे वर्णत्वमस्ति नास्ति। वर्णत्वं व्यापकं न भवति, अर्थवत्वस्य व्यापकं। किञ्च तेन लाभः कोऽपि नास्ति। वर्णत्वमिति अक्षरं वा विवक्ष्यतां, तथापि अर्थवत्वस्य व्यापकं तत् न भवति। अक्षरम् अन्यस्य कोऽपि प्रश्नः जिज्ञासाः मैक् दीयताम्। भवद्भिः उच्यताम्। यत्र पूर्वमुक्तमासीत् यत् अर्थवान् इत्यस्य अर्थवत् इति शब्दस्य प्रयोजनम् अस्ति यत् वनम् अत्र वनघटकस्य अकारस्य प्रातिपदिकसंज्ञा मा भूत्। पुनः अन्ते एवम् उक्तमस्ति यत् नैव युतं न्यायस्य अनित्यत्वं ज्ञापयितुमस्ति अस्य अर्थः प्रयोजनं। तर्हि किमर्थमस्ति? उभयोः कृते एव अस्ति यद्वा एकस्य एव कृते? वदतु, कः वक्ष्यति उत्तरं? वदतु। प्रश्नः कः? प्रश्नः अस्ति यत् अर्थवत् ग्रहणस्य किं प्रयोजनम् एकं प्रदर्शितम्।
पूर्वं प्रयोजनमासीत् यत् प्रतिवर्णं प्रति संज्ञामाभूत्। द्वितीयं प्रयोजनमासीत् अस्याः परिभाषायाः अनित्यत्वज्ञापनाय। अत्र धनं वनम् इत्यादौ अत्र एकमेव प्रयोजनं विद्यते। तस्याः परिभाषायाः अनित्यत्वज्ञापनाय। ज्ञापनं ज्ञापनं। वस्तुतः तत् अन्येन किमपि वक्तव्यमस्ति अस्मिन् विषये? प्रश्नं वदतु। सम्यक् प्रश्नम् उपस्थापयतु, सम्यक् न उक्तवती। मम प्रश्नः एतदस्ति यत् अस्य विषयस्य आरम्भे एवम् उक्तमासीत् यत् अर्थवत् अस्य प्रयोजनम् अस्ति यत् वनं धनम् इत्यत्र यत् वनघटकस्य अकारः वर्तते तर्हि तस्य प्रातिपदिकसंज्ञा मा भूत्। यतोहि इदम् अनर्थकमस्ति तर्हि अस्य प्रातिपदिकसंज्ञा मा भूत्। एतदर्थमेव अत्र अर्थवत् इति शब्दः गृहीतः। पुनः अन्ते एवम् उक्तमस्ति यत् अस्य अर्थवत् शब्दस्य ग्रहणं केवलं नैव युतं न्यायस्य अनित्यत्वं ज्ञापयितुमस्ति। तर्हि उभयोः अनन्तरम् उक्तम् उत्तरार्थमस्ति तत्। आम्, अर्थवत् ग्रहणम् उत्तरार्थमस्ति। उत्तरार्थं तु अस्ति एव। उत्तरार्थं सदपि अत्र नैव युक्तन्यायस्य अनित्यत्वज्ञापकम् अपि भवति। परञ्च अस्ति नियमः यत् अर्थवत् ग्रहणे नानार्थकस्य ग्रहणम् इति परिभाषा तत्रैव प्रवर्तते। तद्विषये प्रश्नः नास्ति। वदतु भवान्। एवं नाम अर्थवत् पदं यत् सूत्रे अस्ति अवगतं वा? भवान् किं वक्ष्यति? वदतु भवतः कः अभिप्रायः? धातु पर्युदासे नैव तस्य नित्यत्वं तत्र सिद्ध्यति। किम् अर्थवत् इत्यत्र अर्थवत् धातुरः प्रत्ययः प्रातिपदिकम् इत्यस्मिन् सूत्रे तत्र अर्थवत्वं लभ्यते। तत्र अर्थवत् इति पदस्य वैयर्थं सिद्ध्यति यत् किं तत्र धातु एवं प्रत्यये पर्युदासेनैव किं तस्य लाभः सिद्ध्यति। तस्य अर्थवत् इति पदस्य तत्र तल् लभ्यते। अर्थवत् इति पदं लभ्यते। एवं तत् उक्तं पूर्वम्। एवं च तत्र अनन्तरं यदुक्तं तत्र तस्याः परिभाषायाः नित्यत्वं ज्ञापनाय तत्र सम्यक्। इदानीं किमस्ति? अर्थवत् इति पदस्य प्रयोजनं यदुक्तं धनं वनम् इति अर्थवत् ग्रहणस्य। वस्तुतः अर्थवत् ग्रहणस्य तत् अर्थवत् पदाभावेपि सूत्रे अर्थवत् पदस्य अभावेपि अर्थवत् इति पदस्य अभावेपि तस्य वारणं भवति। धन वन घटकस्य प्रत्येकं वर्णस्य प्रातिपदिकसंज्ञायाः वारणं भविष्यति। कथं भविष्यति? नैव युक्तन्यायेन तस्य वारणं भविष्यति। तर्हि अर्थवत् इति पदं किमर्थमिति शङ्का तथैव तिष्ठति। अर्थवत् इति पदं तस्य उपादानस्य इदं प्रयोजनं न सिद्धं। यतोहि पर्युदासेन अधातुरिति पर्युदासेन अर्थवत्वस्य लाभः भवति। तदर्थम् अर्थवत् पदं न ग्राह्यं खलु। तर्हि अर्थवत् पदं किमर्थं? तर्हि उत्तरार्थम् इति उक्तम्। उत्तरार्थमस्ति वस्तुतः अस्मिन् सूत्रे तथा प्रयोजनं किमपि नास्ति। तथापि उत्तरार्थं सदपि किञ्चित् प्रयोजनम् अत्रापि साधयितुं तत्पदं शक्नोति। अर्थवत् इति पदं किं तत् प्रयोजनं? तर्हि न्यायस्य अनित्यत्वरूपं प्रयोजनम्, अनित्यत्वज्ञापकत्वं तस्य सम्भवति। तावदेव अस्ति। वस्तुतः अर्थवत् पदस्य व्यावर्त्यं नास्ति। तत् अर्थवत् पद तैः उक्तम् अर्थवत् पदार्थस्य
अत्र उपस्थितिः अपेक्षिता अर्थवत् पदार्थस्य अपेक्षा अस्ति अत्र तेन पदेनैव सः पदार्थः लब्धव्यः इति नास्ति खलु पदार्थः पदजन्य प्रतीति विषयीभूतः अर्थः पदेन यस्य अर्थस्य प्रतीतिः भवति सः पदार्थः पदार्थस्य अत्र सूत्रे अपेक्षा अस्ति अर्थवत् पदार्थ तेन निरर्थकस्य वारणं भवति अर्थवत् पदार्थस्य लाभः अर्थवत् शब्देनैव कर्तव्यः इति नियमः नास्ति यथा कथञ्चित् अन्येनापि उपायेन यदि अर्थवत् पदार्थस्य लाभः भवति चेत् तर्हि अर्थवत् पदं तदर्थं नावश्यकम् हाँ अन्यस्य अस्ति अथवा अग्रे पठामः हाँ अग्रे वदतु विशिष्टं रूपम् इत्युक्ते तत्र शब्दस्य यत् रूपं नाम आनुपूर्वी भवति खलु शब्दगतः धर्मविशेषः आनुपूर्वी यथा राम इति शब्दः राम इति शब्दस्य रूपं किं तर्हि रेफोत्तरवर्ती आकारोत्तरवर्ती मकारोत्तरवर्ती अत्व इति आनुपूर्वी तादृश अत्व विशिष्टः राम इति शब्दः तादृश आनुपूर्वी मत्वं विशिष्टरूपम् इत्यस्य अर्थः एवञ्च यदा विशिष्टरूपोपादानं वर्तते तदा एव सः भाषायाः प्रयोगः। अवगतम् अस्तु अग्रे पठामः कुत्र अस्ति क्रमः वदतु मैक् धातुः इति किम् अहं न लोपो मा भूत् न च कार्यकालपक्षे बस अलम् अधातुरिति किं सूत्रे अधातुग्रहणं किमर्थम् अप्रत्यय अर्थवदप्रत्यय प्रातिपदिकम् इत्येव सूत्रेताम् अधातुः इत्यस्य ग्रहणं मास्तु तर्हि उच्यते एवम् अधातुग्रहणाभावे प्रत्ययभिन्नस्य प्रत्ययान्तभिन्नस्य अर्थवच्छब्दस्वरूपस्य प्रातिपदिकसंज्ञा स्यात् इति सूत्रस्य अर्थः स्यात् एवञ्च सति अहन् इत्यत्र हन् धातोः लङि सिप् लङ्गास्थाने मध्यमपुरुषैकवचनसंज्ञके सिपि कृते अडागमे कृते लुं लङ् लृङ् षडुदात्तः इत्यनेन अडागमे कृते सकारस्य इतश्चेत्यनेन इकारस्य इतश्चेत्यनेन लोपे सकारस्य हल्ङ्याभ्यो दीर्घात् सुतिस्य भृक्तं हल् इत्यनेन लोपे अहन् इति रूपं निष्पद्यते लङ्लकारे अहन् इति रूपम् इदानीम् अहन् इति तत्र यदागमन्यायेन धातुः वर्तते यदागमास्तद्गुणीभूतास्तद्ग्रहणेन गृह्यन्ते हन् इति धातुः अस्ति हन् धातोः अडागमः जातः तर्हि अडागम विशिष्टे अहन् इत्यत्र अपि धातुत्वं वर्तते यदागम परिभाषा किं करोति आगमी वृत्ति धर्मस्य आगम विशिष्टे आरोपं करोति आगमी वृत्ति धर्मस्य आगम विशिष्टे आरोपः तया परिभाषया क्रियते प्रकृते आगमी हन् आगमः अट् तर्हि आगमी वर्तते हन् तस्य अट् आगमः जातः तर्हि आगमी हन् तद्वृत्तिधर्मः धातुत्वं तस्य आगम विशिष्टे इत्युक्ते अड् विशिष्टे हन् इत्यत्र अहन् इत्यत्र तस्य धातुत्वस्य आरोपः तया परिभाषया क्रियते तथा च अहन् इत्यपि धातुः भवति इदानीम् अस्य प्रातिपदिकसंज्ञा स्यात्
कथं स्यात् तत्र प्रत्ययभिन्नत्वम् अस्ति, प्रत्ययान्त तदादि भिन्नत्वमपि अस्ति। प्रत्ययान्तः अस्ति वा अहन् इति? अस्ति वा? अस्ति चेत् पश्यामः। इदानीं तु न दृश्यते खलु, तत्र कोऽपि प्रत्ययः श्रूयते वा? अहन् न श्रूयते। तर्हि प्रत्ययान्त भिन्नत्वम् अथवा प्रत्ययान्त तदादि भिन्नत्वम् अस्ति, तत्र अर्थवत्वमपि अस्ति। तथा च अहन् इत्यस्य प्रातिपदिकसंज्ञा स्यात्। आगच्छति भोः। इदानीम् अधातुः इत्यस्य अभावे प्रत्ययभिन्नत्वात् प्रत्ययान्तभिन्नत्वात् अर्थवत्वात् च अहन् इत्यस्य प्रातिपदिकसंज्ञा स्यात्। सत्याञ्च प्रातिपदिकसंज्ञायां न लोपः स्यात्। न लोपः स्यात्। अवगतं वा? तथा च तन्माभूत् एतदर्थम् अधातुः इति सूत्रे अधातुग्रहणं क्रियते। अधातुग्रहणं क्रियते चेत् अत्र धातुभिन्नत्वं नास्ति, अत्र धातुत्वमेव वर्तते। यदागमन्यायेन अटविशिष्टे अहन् इत्यत्र धातुत्वमेव वर्तते, अतः धातुभेदः न गच्छति। भेदः कुत्र भवति? तत्र भेदीयप्रतियोगितावच्छेदकः धर्मः भवति, तं विहाय सर्वत्र भेदः तिष्ठति। घटभेदः कुत्र भवति? घटत्वं यत्र अस्ति तं विहाय सर्वत्र घटभेदः भवति। भेदीयप्रतियोगितावच्छेदकः धर्मः यत्र भवति, भेदस्य स्वप्रतियोगितावच्छेदकधर्मेण सह विरोधः। भेदः कुत्र न तिष्ठति? यत्र भेदीयप्रतियोगितावच्छेदकधर्मो भवति तत्र भेदः न तिष्ठति। तर्हि प्रकृते धातुभेदः कुत्र भवेत्? यत्र धातुत्वं न भवेत् तत्रैव खलु धातुभेदः भवेत्। प्रकृते तु धातुत्वमस्ति यदागमन्यायेन, अतः अत्र धातुभेदः वक्तुं न शक्यते। तस्मात् अर्थवदिति सूत्रेण तस्य प्रातिपदिकसंज्ञा न भवति अहन् इत्यस्य। एवञ्च न लोपाद्यापत्तिः नास्ति। अतः अधातुः इत्यस्य ग्रहणम्। अग्रे अधातुरिति किं? पुनः आवृत्तिः कर्तव्या तस्य पङ्क्तस्य अनन्तरम् अग्रिमा। अधातुः इति किम्? अहन् न लोपो मा भूत्, न च कार्यकालपक्षे प्रत्ययान्तत्वेन पर्युदासो अस्तु इति वाच्यम्। इदानीं कार्यकालं संज्ञापरिभाषम्, यथोद्देशं संज्ञापरिभाषम् इति पक्षद्वयं संज्ञाशास्त्राणां परिभाषाशास्त्राणां च विषये वर्तते अस्मिन् शास्त्रे। तत्र कार्यकालं संज्ञापरिभाषम् इत्युक्ते यदा कार्यं तदा संज्ञा, यत्र कार्यं उपस्थितं द्रष्टव्यं। यदा कार्यं किमपि कर्तव्यमस्ति तदा संज्ञा कर्तव्या। इदानीं किमस्ति? अहन् इत्यस्य नलोपप्रातिपदिका। इदानीं नलोपप्रातिपदिकान्तस्य इत्यनेन नलोपः कर्तव्यः अस्ति। तर्हि नलोपरूपं कार्यं यदा कार्यं कर्तव्यमस्ति तदा अस्य प्रातिपदिकसंज्ञा वक्तव्या। तर्हि तदा किं भवति? इदानीम् अहन् इत्यस्य यदा प्रातिपदिकसंज्ञा क्रियते तदानीं प्रत्ययलोपे प्रत्ययलक्षणम् इति सूत्रेण, प्रत्ययलोपे प्रत्ययलक्षणम् इति सूत्रेण लुप्यमानस्य प्रत्ययस्य स्थानिवद्भावः भविष्यति। स्थानिवद्भावे कृते सति इदानीं प्रत्ययान्तत्वमेव अत्र वर्तते। अहन् इत्यत्र स इति लुप्तः प्रत्ययः, तस्य स्थानिवद्भावः कृतः, तर्हि प्रत्ययान्तत्वमेव आगतम् अत्र। तर्हि प्रत्ययान्तत्वमेव आगतं चेत् तत्र प्रत्ययान्तभिन्नत्वं नास्ति। तर्हि अधातुरित्यस्य अभावे अपि प्रत्ययान्तभिन्नत्वाभावात् अहन् इत्यस्य पूर्वसूत्रेण प्रातिपदिकसंज्ञा न भवितुमर्हति। अतः तदर्थम्
अधातुरिति नावश्यकम्। अधातु इत्यस्य इदानीं भवद्भिः प्रयोजनं किम् उक्तम्? अहन् इत्यस्य प्रातिपदिकसंज्ञा व्यावृत्ति अधातु ग्रहणस्य प्रयोजनम् इति उक्तं खलु। तत्तु अधातु ग्रहणं विनापि अधातु ग्रहणं विनापि तत् प्रयोजनं सिद्ध्यति। अहन् इत्यस्य प्रातिपदिकसंज्ञापत्तिः नास्ति। कुतः? कार्यकालपक्षे नाम यदा कार्यं तदा संज्ञा। इदानीम् अहन् इति रूपं निष्पाद्य इदानीं कार्यं कर्तव्यमस्ति, नलोपरूपं कार्यं, नलोपप्रातिपदिकान्तस्य। तत्र सूत्रे प्रातिपदिकम् इति पदमस्ति। अतः प्रातिपदिकसंज्ञा नलोपप्रातिपदिकान्तस्य इति सूत्रस्य प्रवृत्तिकाले तस्य अहन् इत्यस्य प्रातिपदिकसंज्ञा कर्तव्या अस्ति। तस्यां स्थितौ तस्मिन् काले प्रत्ययलोपे प्रत्ययस्तु लुप्तः अस्ति। हल्याभ्यो दीर्घात्सुतिस्य वृत्तं हल्, तेन प्रत्ययः गतः, तस्य प्रत्ययस्य लोपः जातः। तर्हि प्रत्ययलोपे प्रत्ययलक्षणम् इत्यनेन प्रत्ययलक्षणं भविष्यति, प्रत्ययस्य स्थानिवत् भावो भविष्यति। तथा च प्रत्ययान्त तदादित्वमेव आगतं। तत्र प्रत्ययान्त तदादि भिन्नत्वम् अथवा प्रत्ययान्त भिन्नत्वं तत्र नास्ति तस्मिन् काले। तर्हि तस्य प्रातिपदिकसंज्ञा नैव भविष्यति। तर्हि प्रातिपदिकसंज्ञाभागात् तत्र न लोपापत्तिरपि नास्ति। अतः अधातुग्रहणस्य यत् प्रयोजनमुक्तं तन्न सिद्ध्यति। अवगतं वा? आवृत्तिं कृत्वा अग्रे वक्तव्यम्। कार्यकालपक्षे प्रत्यान्तत्वेन पर्युदासो अस्तु इति वाच्यं। प्रत्यक्षणेनोक्त पर्युदासा प्रवृत्तिः न हि सम्बुद्धयोः इति निषेधेन ज्ञापितत्वात्। तदानीं किमुच्यते? प्रत्ययलोपे प्रत्ययलक्षणम् इति सूत्रेण लुप्यमानं प्रत्ययम् आदाय प्रत्ययान्त पर्युदासः न प्रवर्तते। प्रत्ययलोपे प्रत्ययलक्षणमिति सूत्रेण प्रत्ययस्य स्थानिवत् भावं कृत्वा प्रत्ययान्त पर्युदासः इत्युक्ते अप्रत्ययः इति पर्युदासः, प्रत्ययान्त पर्युदासः। अर्थवत् सूत्रे प्रत्ययान्त पर्युदासः अस्ति खलु। तस्य प्रवृत्तिः यत्र प्रत्ययलोपे प्रत्ययलक्षणम् इत्यनेन प्रत्ययः आनीयते, तद् आदाय प्रत्ययान्त पर्युदासस्य प्रवृत्तिः न भवति। तर्हि प्रकृते किं क्रियते? प्रत्ययलोपे प्रत्ययलक्षणम् इति सूत्रेण खलु सिप् प्रत्ययस्य स्थानिवत् भावं कृत्वा उच्यते प्रत्ययान्तः एव अस्ति, प्रत्ययान्त भिन्ना नास्ति इति कृत्वा अर्थवत् इति सूत्रेण प्रातिपदिकसंज्ञा न भविष्यति इति उच्यते खलु। तर्हि प्रकृते तथा वक्तुं न शक्यते। प्रत्ययलोपे प्रत्ययलक्षणम् इति सूत्रेण प्रत्ययमादाय प्रत्ययान्त पर्युदासः न प्रवर्तते। एवञ्च प्रकृते तथा वक्तुं न शक्यते। तत्र भवति जिज्ञासा, किं प्रमाणं? तर्हि उच्यते न हि सम्बुद्ध्यो इति सूत्रं प्रमाणम्। अनेन सूत्रेण किं क्रियते? नौ सम्बुद्धौ च परतः नस्य लोपो न स्यात्। नकार लोपस्य निषेधः अनेन सूत्रेण क्रियते। हे राजन्, राजन् इति शब्दात् संबोधने एकवचन संज्ञके प्रत्यये कृते सति राजन्सु इत्यवस्थायां सु इत्यस्य हीयादिलोपे राजन् इति स्थितौ इदानीं नलोप प्रातिपदिकान्तस्य इति सूत्रेण राजन् घटक नकारस्य लोपः प्राप्तः। तस्य लोपस्य निषेधार्थं नङि सम्बुद्ध्योः इत्यत्र सम्बुद्धिग्रहणम् अस्ति। गीग्रहणं व्योमन् इत्यत्र न लोपस्य निषेधार्थम् अस्ति। तत् छन्दसि उदाहरणं भवति। गीग्रहणस्य छन्दसि एव उदाहरणं, छन्दो विषयत्वमेव अस्ति। तत्र किं क्रियते? सम्बुद्धौ परतः न लोपस्य निषेधः क्रियते खलु। इदानीं
कार्यकालं संज्ञा परिभाषणं कार्यकालपक्षे इदानीम् अस्माभिः सम्बुद्धौ परतः नकारलोपस्य निषेधः कर्तव्यः निषेधार्थं नलोपस्य प्राप्तिः वक्तव्या नलोपस्य प्राप्तिः नलोपः प्रातिपदिकान्तस्य इति सूत्रेण वक्तव्या इदानीं नलोपः प्रातिपदिकान्तस्य इत्यनेन यदा नलोपः प्रसज्यते तदानीं तस्य प्राप्त्यर्थं तस्य प्रातिपदिकसंज्ञा इदानीं पुनः कर्तव्या पूर्वं जातं यत् पूर्वं या प्रातिपदिकसंज्ञा जाता सा जाता यथोद्देशपक्षः इति उच्यते यथोद्देशपक्षे तु एकवारं संज्ञा जाता अनन्तरं विभक्तिः आनीता विभक्तिमानीय तस्य लोपः कृतः इदानीं पुनः प्रातिपदिकसंज्ञा यदा कार्यं तदा संज्ञा कार्यकालं संज्ञा परिभाषणं तर्हि इदानीं पुनः प्रातिपदिकसंज्ञा कर्तव्या अस्ति कार्यकालपक्षे तर्हि अस्यां स्थितौ प्रत्ययलोपे प्रत्ययलक्षणम् इत्यनेन लुप्यमानं प्रत्ययमादाय पुनः प्रत्ययान्तपर्युदासः यदि भवति चेत् तर्हि राजन् इत्यस्य प्रातिपदिकसंज्ञा स्याद् वा इदानीं राजन् सु इति आसीत् खलु सुप्रत्ययस्य लोपः जातः राजन् इति जातम् इदानीम् अस्य प्रातिपदिकसंज्ञा वक्तव्या न वा किमर्थं वक्तव्या नलोप प्रातिपदिकान्तस्य इत्यस्य प्राप्तिः प्रदर्शनीया नलोप प्रातिपदिकान्तस्य इत्यस्य प्राप्ति प्रातिपदिकसंज्ञकं यत् पदम् अथवा प्रातिपदिकान्तं यत् पदं यत् किमपि तत्र प्रातिपदिकसंज्ञकं पदम् अपेक्षितमस्ति तर्हि प्रातिपदिकसंज्ञा अत्र वक्तव्या राजन् इत्यस्य अस्यां स्थितौ तत्र प्रत्ययलोपे प्रत्ययलक्षणम् इत्यनेन पुनः सुप्रत्ययः आगमिष्यति सम्बुद्धिसंज्ञकः सुप्रत्ययः आगमिष्यति चेत् इदानीम् अयं प्रत्ययान्तः एव सञ्जातः तर्हि प्रत्ययान्तः सञ्जातश्चेत् प्रत्ययान्तभिन्नः नास्ति राजन् इति शब्दः प्रत्ययान्तभिन्नत्वम् अत्र नास्ति अतः इदानीम् अस्य प्रातिपदिकसंज्ञा एव न सिद्ध्यति तर्हि न सिद्ध्यति चेत् नकारस्य लोपः एव न प्राप्तः लोप एव न प्राप्तश्चेत् न हि सम्बुद्ध्योः इति सूत्रं व्यर्थम् तत्र सम्बुद्धिग्रहणं किं सम्पूर्णं सूत्रमेव व्यर्थं भवति तत्र निषेधः व्यर्थः भवति न हि सम्बुद्ध्योः इति निषेधः व्यर्थः भवति तदेव व्यर्थीभूय किं ज्ञापयति यत् प्रत्ययलोपे प्रत्ययलक्षणम् इति सूत्रेण स्थानिवद्भावं कृत्वा प्रत्ययान्तपर्युदासस्य प्रवृत्तिः न भवति प्रत्ययान्तपर्युदासः न प्रवर्तते इति ज्ञापयति तथा च प्रकृते अहन् इत्यत्रापि प्रत्ययलोपे प्रत्ययलक्षणम् इति सूत्रेण लुप्यमानस्य प्रत्ययस्य स्थानिवद्भावं कृत्वा कार्यकालपक्षे तत्र प्रत्ययान्तपर्युदासः अत्र स्यात् तथा च प्रातिपदिकसंज्ञायाः आपत्तिः नास्ति इति वक्तुं न शक्यते प्रत्ययान्तपर्युदासः न प्रवर्तते एवं न प्रवर्तते इति कृत्वा अहन् इत्यस्य प्रातिपदिकत्वापत्तिः तदवस्था अतः अहन् इत्यस्य प्रातिपदिकत्ववारणार्थम् अधातुः इत्यस्य ग्रहणं कर्तव्यम् अवगतम् अधातुग्रहणे कृते तस्य धातुभिन्नत्वाभावात् प्रातिपदिकसंज्ञा न प्रत्यय लक्षणे नोक्त पर्युदासा प्रवृत्तेः न ङि सम्बुद्धयोः इति निषेधेन ज्ञापितत्वात् कथम अन्यथा राजित्यादौ न लोपः स्यात् कथम अन्यथा राजा इत्यादौ न लोपः स्यात् राजा इत्यत्रापि न लोपः कर्तव्यः अस्ति राजन् शब्दात् सुप्रत्यये कृते सति तत्र उपधादीर्घे कृते उपधादीर्घे कृते अन्तरङ्गत्वात् उपधादीर्घे कृते राजान् सु इति भवति राजान् सु सु इत्यत्र उकारस्य इत्संज्ञा लोपः
राजान् स इति भवति। इदानीं सकारस्य हल्ङ्यादि लोपः, इदानीं राजान् इति भवति। इदानीम् अस्य नल अत्र नलोपः प्रातिपदिकान्तस्य इत्यनेन नलोपः कार्यः, नलोपः कर्तव्यः। तर्हि यदा कार्यं तदा संज्ञा, इदानीं संज्ञा कर्तव्या। संज्ञा अत्र प्रत्ययलोपे प्रत्ययलक्षणम् इत्यनेन किं प्रत्ययः आगमिष्यति, लुप्यमानस्य प्रत्ययस्य स्थानिवत् भावो भविष्यति। तेन प्रत्ययान्तपर्युदासस्य प्रवृत्तिः यदि स्यात् तर्हि राजान् इति तु प्रातिपदिकमेव न स्यात्। प्रातिपदिकं न स्यात् चेत् नलोपः न स्यात्। अत्र तु नलोपः इष्टः, अत्र तु नलोपः इष्टः, इष्टः नलोपः न स्यात्। तथा च राजा इति रूपस्य सिद्धिः न, तक्षा राजा इत्यादि रूपाणां सिद्धिः न स्यात्। तस्मात् प्रत्ययलोपे प्रत्ययलक्षणम् इत्यनेन प्रत्ययं लुप्यमानं प्रत्ययमादाय प्रत्ययान्तपर्युदासो न प्रवर्तते इति अवश्यं स्वीकर्तव्यम्। अवगतम्? एवञ्च अधातु ग्रहणसार्थक्यम् एवमेव उपपादनीयमस्ति। अस्तु, अग्रे। अप्रत्ययः किं हरिषु करोषि अत्र सुप् सिपोर् मा भूत्। भवती अन्यस्मै दीयताम्। अप्रत्ययः इति किं? हरिषु करोषि इत्यत्र सुप् सिपोर् मा भूत्। इदानीम् एतावता प्रत्ययपर्युदासे मानमुक्तम्, प्रत्ययान्तपर्युदासे मानं, सर्वप्रथमं प्रत्ययान्तपर्युदासे प्रमाणमुक्तम्, अनन्तरं प्रत्ययपर्युदासे प्रमाणमुक्तम्, अनन्तरम् अर्थवद्ग्रहणस्य प्रयोजनं चिन्तितम्, अनन्तरम् अधातुग्रहणस्य प्रयोजनं चिन्तितम्। एतावता इदमेव जातम्। इदानीं किमुच्यते? अप्रत्ययः इत्यस्य प्रयोजनं चिन्त्यते। प्रत्ययपर्युदासे प्रमाणम् अन्यत्, प्रयोजनं तस्य अन्यत्। प्रत्ययान्तपर्युदासे प्रमाणं दत्तं, प्रयोजनं नोक्तम्। प्रयोजनं किमस्ति इति नोक्तम्, उक्तं नोक्तं खलु? अर्थवत् इत्यस्य प्रयोजनम् उक्तम्, अधातुरित्यस्य प्रयोजनम् उक्तम्। इदानीम् अप्रत्ययः इत्यस्य प्रयोजनम् उच्यते। तत्र अप्रत्ययः इत्यत्र प्रत्ययभिन्नं प्रत्ययान्तभिन्नम् इति अर्थद्वयमस्ति। तत्र प्रत्ययभिन्नत्वम् इति विशेषणं किमर्थम्? तर्हि उच्यते हरिषु करोषि इत्यत्र सु एवं षि, सि इति यद्वर्तते, सिप् प्रत्ययः, सुप् प्रत्ययः, सिप् प्रत्ययः, अनयोः प्रातिपदिकसंज्ञा मा भूत्। एतदर्थं प्रत्ययभिन्नत्वम् इत्यपि विशेषणं दातुम्। यदि प्रत्ययभिन्नत्वम् इति विशेषणं न दीयते चेत् सि एवं सु उभयत्र धातुभिन्नत्वमस्ति, एवं अर्थवत्वमपि अस्ति। धातुभिन्नत्वम् अर्थवत्वम् एतदुभयमस्ति, एवं प्रत्ययान्तभिन्नत्वमपि अस्ति। प्रत्ययान्तपर्युदासः इदानीम् अस्ति, प्रत्ययपर्युदासः मास्तु। प्रत्ययपर्युदासः न भवति, प्रत्ययान्तपर्युदासः अस्ति। तर्हि प्रत्ययान्त तदादिभिन्नत्वं सु सि इत्यत्र वर्तते। धातुभिन्नत्वमपि अस्ति, अर्थवत्वमपि अस्ति। तथा च सु सि अनयोः प्रातिपदिकसंज्ञा स्यात्। सुप् सिपोर् मा भूत्। प्रातिपदिकसत्याञ्च प्रातिपदिकसंज्ञायां स्वादयः स्युः। सुप्रत्ययस्य उत्पत्तिः स्यात्, तेषां लुक् अपि स्यात्, प्रत्ययानां लुक् स्यात्, अस्य पदत्वं स्यात्। पदत्वे सति षत्वनिषेधः पदादित्वादेव स्यात्, सातिग्रहणं पुनः व्यर्थमेव स्यात्। सात्पदाद्यो इत्यत्र सातिग्रहणं व्यर्थमेव स्यात् इत्यादिकं वर्तते। प्रयोजनं टीकायां चिन्तितमस्ति। भवतु, इदानीम् अवगतं खलु? सुप् सिप् अनयोः प्रातिपदिकत्वापत्तिः तन्मा भूत्। एतदर्थं प्रत्ययपर्युदासः कर्तव्यः। प्रत्ययस्य पर्युदासे कृते सति अत्र प्रत्ययभिन्नत्वं नास्ति इति कृत्वा अनयोः प्रातिपदिकसंज्ञा न भवति। अग्रे। अप्रत्ययः किं
हरिषु करोषि इत्यत्र सुप्सिपोर् मा भूत् अप्रत्ययान्तः किं तत्रैव विभक्तिविशिष्टयोर्मा भूत् इदानीं प्रत्ययान्त भिन्नत्वम् इति विशेषणं किमर्थम् इति उच्यते। प्रत्ययान्त भिन्नत्वम् इति विशेषणं किमर्थम् तर्हि उच्यते तत्र प्रत्ययान्त भिन्नत्वम् इति नोच्येत यदि तथा सति तत्रैव हरिषु करोषि अत्रैव विभक्ति विशिष्टयोः नाम हरिषु विभक्ति विशिष्टस्य सुविशिष्टस्य सिप् विशिष्टस्य करोषि इत्यस्य प्रत्ययान्त तदादेः प्रातिपदिकत्वापत्तिः तत्र प्रत्ययान्त तदादौ प्रत्यय भिन्नत्वम् एव हरिषु इति प्रत्ययः नास्ति खलु प्रत्यय भिन्नत्वम् अस्ति धातु भिन्नत्वम् अस्ति अर्थवत्वम् अस्ति तर्हि हरिषु इत्यस्य प्रातिपदिकसंज्ञा स्यात् करोषि इत्यस्यापि प्रातिपदिकसंज्ञा स्यात् सत्याञ्च प्रातिपदिकसंज्ञायां किं स्यात् सुपो धातु प्रातिपदिकयो इत्यनेन सुपः लुक् स्यात् प्रातिपदिकावयवस्य सुपः लुक् स्यात् हरिषु इत्यत्र सु इत्यस्य लुक् स्यात् करोषि इत्यत्र षि इत्यस्य लुक् एव स्यात् सुप् सिपोः प्रातिपदिकत्वं स्यात् सुबुत्पत्तिस्तु नापादिता सुबुत्पत्तिः नापादिता तत्र सातिग्रहणस्य वैयर्थ्यमेव टीकाकृतिभिः उक्तम् सुबुत्पत्तिस्तु नापादिता नास्ति गमकं नास्ति किमपि सुबुत्पत्तौ गमकं किमपि नास्ति तद् विचारः भविष्यति ग्रन्थमूले तु सुबुत्पत्तिः नापादिता खलु हरिषु करोषि इत्यत्र सुप् सिपोर् मा भूत् तावदेव उक्तम् किमपि उक्तं वा सत्याञ्च तयोः प्रातिपदिकसंज्ञायां किं स्यात् इत्यादिकम् उक्तं वा सुबुत्पत्तिः नापादिता ग्रन्थकारे दोषः कः इति चेत् तत्र सुबुत्पत्तिः नाम तत्र सातिग्रहणस्य वैयर्थ्यं टीकाकृतिभिः प्रतिपादितम् अस्तु अग्रे वदतु अप्रत्ययान्तः किं तत्रैव विभक्ति विशिष्टयोर्मा भूत् अग्रे नचान्तवद्भावेन काण्डे कुड्ये इत्यादौ प्रातिपदिकत्वं स्यादेव इदानीं शङ्का वर्तते अतः धातु भिन्नत्वं प्रत्यय भिन्नत्वं प्रत्ययान्त भिन्नत्वम् एतत् सर्वम् अस्ति अस्य सर्वस्यापि प्रयोजनं वर्तते अर्थवत् शब्द धातु भिन्न प्रत्यय भिन्न प्रत्ययान्त भिन्न अर्थवत् शब्द स्वरूपस्य प्रातिपदिकसंज्ञा स्यात् इति सूत्रार्थः निष्पन्नः किन्तु एवं स्वीकृते सत्यपि काण्डे कुड्ये इति प्रयोगः वर्तते तत्र काण्डे इति सप्तम्यन्तं काण्ड इति शब्दस्य सप्तम्यन्तं वर्तते नपुंसकलिङ्गकः शब्दः तस्मात् इ प्रत्यये तत्र गुणे कृते काण्डे एवमेव काण्ड इ इति अस्ति काण्ड इ इति स्थितौ तत्र गुणे कृते अ इ अनयोः अकार इकारयोः अकारेकारयोः स्थाने पूर्वपरयोः स्थाने गुणः एकारादेशः भवति तथा च काण्डे एवं कुड्ये इत्यत्रापि तथैव अस्ति अत्र किम् उच्यते अत्र एकादेशः अस्ति खलु ए काण्डे इत्यत्र ए कुड्ये इत्यत्र ए तस्मिन् एकादेशे एकारे पूर्वान्तवद्भावेन पूर्वान्तवद्भावो नाम तत्र अन्तादिवच्च इति सूत्रं वर्तते तेन सूत्रेण पूर्वान्तवद्भावः एवं परादिवद्भावः क्रियते नाम अतिदेशः पूर्वान्तवद्भावो नाम गी प्रत्ययः सप्तमी एकवचन सप्तम्येकवचने गी प्रत्यय नपुंसकलिङ्ग गी गी
सप्तमी एकवचने कः प्रत्ययः भवति? हि प्रत्ययः। तर्हि किं भवति? काण्डे इति भवति न वा? ज्ञाने इति भवति न वा? तद्वत् काण्डे इति भवति, फले, ज्ञाने, काण्डे। तर्हि इदानीम् अत्र पूर्वान्तवद् भावो नाम एकादेशस्य यः पूर्वस्थानी तद्वृत्तिः यो धर्मः अथवा तद्वृत्तयः ये धर्माः ते कृतैकादेशेऽपि अतिदिश्यन्ते। नाम कथं भवति? एकादेशः अत्र कः अस्ति? एकारः। तस्य पूर्वस्थानी कः अस्ति? तद्घटितः यः समुदायः, तद्घटितसमुदायः कः अस्ति? काण्ड इति समुदायः। तद्वृत्तिः धर्मः, तद्वृत्तयः धर्म प्रातिपदिकत्वम्, तद्वृत्तिधर्मः अस्ति न वा? प्रातिपदिकत्वम् अस्ति। तर्हि तस्य प्रातिपदिकत्वस्य ए इत्यत्र एकादेशे पूर्वान्तवद्भावेन अतिदेशः भविष्यति। सर्वमस्ति भवतां धातुभिन्नत्वं प्रत्ययः तत्सर्वमस्तु, अत्र किमपि प्रयोजनं नास्ति। धातुभिन्नत्वमस्ति, प्रत्ययः सर्वमस्तु नाम, तथापि काण्डे कुड्ये इत्यत्र एकारे पूर्वान्तवद्भावेन प्रातिपदिकत्वम् आगमिष्यति। पूर्वान्तवद्भावेन प्रातिपदिकत्वे आगते सति अत्र ह्रस्वो नपुंसके प्रातिपदिकस्य इत्यनेन सूत्रेण अस्य एकारस्य ह्रस्वत्वापत्तिः, एकारस्य ह्रस्वः कः स्यात्? इकारः। एवं तस्मात् सुबुत्पत्तिश्च स्यात्। तर्हि काण्डे इति न स्यात्। अग्रे उच्यताम्। न चान्तवद्भावेन काण्डे कुड्ये इत्यादौ प्रातिपदिकत्वं स्यादेव। अवगतम्? अस्याः पङ्क्तेः आशयः अवगतः? अन्तवद्भावेन काण्डे कुड्ये इत्यत्र एकारस्य प्रातिपदिकत्वं स्यादेव। तथा च ह्रस्वो नपुंसके प्रातिपदिकस्य इति ह्रस्वत्वं सोरुत्पत्तिश्च स्यादिति वाच्यम्। अन्तवद्भावः, आदिवद्भावः, अन्तवद्भावः, परादिवद्भावः भवति, तदपि भवति। कार्यकालपक्षेण इष्टसिद्धेः इदमेव अस्ति। उच्यते तत्र कार्यकालपक्षेण इष्टसिद्धिः भवति। कार्यकालपक्षेण इत्युक्ते यदा ह्रस्वो नपुंसके प्रातिपदिकस्य इति सूत्रेण ह्रस्वः कार्यः तदा प्रातिपदिकसंज्ञा कर्तव्या, तदा प्रातिपदिकसंज्ञा क्रियते। इदानीं किं क्रियते भवद्भिः? काण्डवृत्तिप्रातिपदिकत्वं, काण्डस्य काण्ड इति प्रकृतिभागः यः वर्तते तत्र एकादेशस्य यः पूर्वस्थानी तद्घटितः यः समुदायः काण्ड इति, तस्य तु या प्रातिपदिकसंज्ञा पूर्वं जाता यथोद्देशपक्षे सा तत्प्रातिपदिकत्वम् अन्तवद्भावेन एकारे आनीयते। एकारे आनीय ह्रस्वत्वापत्तिः उच्यते। एवं खलु? किन्तु इदानीं किम् उच्यते? तथा न, अत्र कार्यकालपक्षेण इष्टसिद्धिः भविष्यति। अस्माकम् इष्टसिद्धिः भविष्यति कार्यकालपक्षे। इष्टसिद्धिः नाम ह्रस्वत्वाभावः। ह्रस्वत्वाभावः कार्यकालपक्षेण अस्माभिः साधयितुं शक्यते। कार्यकालपक्षे कथं साधयितुं? तर्हि यदा कार्यं तथा संज्ञा। तर्हि ह्रस्वो नपुंसके प्रातिपदिकस्य इत्यनेन यदा कार्यं कर्तव्यमस्ति ह्रस्वरूपं तदा अस्य प्रातिपदिकसंज्ञा कर्तव्या। तदानीं परादिवद्भावेन अत्र एकारे प्रत्ययत्वमेव आगमिष्यति। एकारे तर्हि प्रत्ययत्वमेव वर्तते एकारे इति कृत्वा परादिवद्भावः एकादेशस्य परस्थानी इकारः, तद्घटितसमुदायः व्यपदेशिवद्भावेन इकार एव, तद्वृत्ति धर्मः प्रत्ययत्वरूपः धर्मः, तस्य धर्मस्य एकारे अतिदेशः भविष्यति। परादिवद्भावे अतिदेशे कृते सति इदानीं प्रत्ययपरिदासः अत्र प्रसज्यते।
परादिवद्भावेन प्रत्ययत्वम् आगमिष्यति। इदानीं तस्य प्रत्ययपर्युदासेन अत्र प्रातिपदिकसंज्ञायाः निषेधो भविष्यति। ते पर्युदासः प्रभवति। तथा च एकारस्य कार्यकालपक्षे एकारस्य प्रातिपदिकत्वं वक्तुं न शक्यते। शक्यते वा? यदा कार्यं तदा संज्ञा। पूर्वप्रवृत्तसंज्ञायाः अतिदेशः भवद्भिः कृतः। पूर्वप्रवृत्तसंज्ञा नाम यथोद्देशपक्षे तत्र या संज्ञा जाता तस्याः स्थानिवद्भावेन कुत्रचित् अतिदेशः भवति, कुत्रचित् पूर्वान्तवद्भावेन अतिदेशः भवितुमर्हति। तर्हि तथा अतिदेशं कृत्वा भवद्भिः ह्रस्वत्वम् आपादितं, किन्तु कार्यकालं संज्ञापरिभाषाम् इत्यपि पक्षः अस्ति। संज्ञाविषये परिभाषाविषये च पक्षद्वयं वर्तते। यथोद्देशं संज्ञापरिभाषं, कार्यकालं संज्ञापरिभाषं, पक्षद्वयमपि अस्ति। अन्यतरेण पक्षेण यदि लक्ष्यस्य सिद्धिः भवति चेत्, अन्यतरेण पक्षेण शंका नाम सिद्धिः भवति चेत् अस्माकम् इष्टं सिद्धम्, एकेन पक्षेण सिद्धं चेत् सिद्धम्। उभयस्मिन्नपि पक्षे इष्टं साधनीयमिति नियमो नास्ति। कार्यकालपक्षे अस्माकम् इष्टं सिद्ध्यति। कार्यकालपक्षे किं भवति? यदा कार्यं कर्तव्यं, ह्रस्वः यदा कर्तव्यः, तदानीं तस्य पुनः प्रातिपदिकसंज्ञा कर्तव्या भवति। पुनः प्रातिपदिकसंज्ञा काले तत्र परादिवद्भावेन एकारे प्रत्ययत्वमेव आगमिष्यति। तथा च प्रत्ययपर्युदासस्य प्रवृत्त्या तस्य प्रातिपदिकसंज्ञा न भविष्यति। न भवति चेत् ह्रस्वो नपुंसके प्रातिपदिकस्य इत्यस्य प्रवृत्तिः न भवति। अवगतं वा? भवत् पूर्वान्तवद्भावः स्वीक्रियते चेत् का संज्ञा भवति? या पूर्वं जाता। इत्युक्ते पूर्वान्तवद्भावः इत्युक्ते यथोद्देशपक्षमाश्रित्य शङ्का। यथोद्देशपक्षमाश्रित्य शङ्का, कार्यकालपक्षमाश्रित्य समाधानं। न न न भवति। पुनः संज्ञा कर्तव्या। पुनः तत्र धातुभिन्नत्वं प्रत्ययभिन्नत्वम् एतत् सर्वं वक्तव्यम्। अतिदेशेन न वक्तुं शक्यते। न बाधकं किमपि नास्ति। पक्षद्वयमपि अस्ति। संज्ञाविषये परिभाषाविषये च पक्षद्वयमस्ति। यथोद्देशं यत्र देशे उपदिश्यते तद्देशे एव गृहीतशक्त्या गृहीतपरिभाषार्थेन च सर्वत्र शास्त्रे व्यवहारः इति एकः पक्षः अस्ति। तत्र भविष्यति किञ्चित् अनेन प्रयोजनम् इति कैयटव्याख्या तत्र वर्तते। इति ज्ञानमात्रेण सन्तुष्य यथा श्रुतार्थग्राही प्रतिपत्रपेक्षोऽयं पक्षः। द्विविधा भवति छात्रः। एकः छात्रः भवति यः अपेक्षा बुद्धिमान्। एकः छात्रः भवति अपेक्षा बुद्धिमान्, अपेक्षा बुद्धिः। एकस्य उपेक्षा बुद्धिः भवति। तर्हि तत्र किं भवति? यस्य अपेक्षा बुद्धिः भवति सः किं चिन्तयति? अस्तु वृद्धिरादि, इदानीं वृद्धिरादि इति गुरुभिः उपदिष्टम्। आकारस्य ऐकारस्य औकारस्य वृद्धिसंज्ञा भवति इति उक्तम्। तर्हि सः अत्यन्तं श्रद्धावान् गुरुवाक्येषु श्रद्धावान् अस्ति। तस्य गुरुभिः उक्तम् अथवा आचार्यैः उक्तं, ऋषिभिः उक्तम् इति कृत्वा अवश्यं किञ्चित् प्रयोजनमस्य भविष्यति इति ज्ञानमात्रेण तस्य सन्तोषः। किं प्रयोजनम् इत्यादिकं न अन्वेषणं न करोति, न अन्विष्यति। किञ्चित् अवश्यं भविष्यति किञ्चित् अनेन प्रयोजनम् इति ज्ञानमात्रेण सन्तुष्यन् यः प्रतिपत्तः सन्तुष्यत् प्रतिपत्रपेक्ष तदपेक्षः एकः पक्षः यथोद्देशपक्षः। तर्हि तस्मिन् सः यथोद्देशपक्षः। इदानीं कस्यचित् काचित् संज्ञा इदानीं प्रकृते किमस्ति?
किमस्ति प्रयोगः कः अस्ति अस्माकम् इदानीं काण्ड इति काण्ड इत्यस्य प्रातिपदिकसंज्ञा जाता प्रातिपदिकसंज्ञा जाता चेत् पुनः तस्य पुनः विभक्त्यादीनाम् उत्पत्तिः भविष्यति तत् सर्वं भविष्यति पूर्वमेव प्रातिपदिकसंज्ञा जाता कृता यदा यदा कार्यं किञ्चित् कर्तव्यमस्ति तदा तदा संज्ञा न क्रियते एकवारं संज्ञा जाता तस्य पुनः यदि कार्यं किमपि कर्तव्यं चेत् तस्य अतिदेशं कृत्वा प्रातिपदिकत्वस्य पदत्वस्य तस्य अतिदेशं कृत्वा तत्तत् कार्यं क्रियते किन्तु कार्यकालपक्षे तथा न भवति कार्यकालपक्षे किं भवति यदा कार्यं तदा संज्ञा कर्तव्या तत्र ज्ञान भविष्यति किञ्चित् अनेन प्रयोजनम् इति ज्ञानमात्रेण न सन्तुष्यति सा किम् अस्य प्रयोजनम् अस्य प्रयोजनं यत्र प्रयोजनं भवति तत्र पुनः संज्ञा क्रियते इदानीं प्रयोजनं नास्ति किमपि चेत् तस्य उपेक्षा क्रियते यदा कार्यं कर्तव्यं किमपि प्रयोजनमस्ति तस्य तदानीं पुनः अनुसन्धानं तस्य संज्ञाशास्त्रस्य परिभाषाशास्त्रस्य अनुसन्धानं क्रियते तेन छात्रेण वृद्धिरेचि इति सूत्रपठनकाले पुनः वृद्धिसंज्ञा कस्य भवति इत्यस्य अनुसन्धानं करोति सः कः उपेक्षा बुद्धिमान् तत्र उपेक्षां कृतवान् यदा वृद्धिरादैच् इति उपदिष्टं तदानीं सः विस्मृतवान् सर्वं तस्य सूत्रस्य किं प्रयोजनं वृद्धिसंज्ञा क्रियते तेन किमपि प्रयोजनं नास्ति अतः व्यर्थं क्रियते तत्सर्वम् आवश्यकं नास्ति उपेक्षा क्रियते तत् भवतु वृद्धिसंज्ञा भवतु तेन किं प्रयोजनमस्माकं किन्तु यदा वृद्धिरेचि इति सूत्रं पठति तदानीं पुनः तस्य अस्तु वृद्धिपदार्थः कः इत्यादि जिज्ञासा जायते तदानीं पुनः वृद्धिरेचि इति सूत्रं तत्र तस्मिन् देशे इत्युक्ते यत्र वृद्धिरेचि इति वर्तते तस्मिन् देशे तस्य आनयनं कृत्वा इत्युक्ते स्मृत्वा तत्र पुनः वाक्यार्थबोधः तस्य भवति तदनन्तरं पुनः ते वृद्धिरेचि इति सूत्रेण वृद्धि कुत्रचित् क्रियते अवगतं वा तर्हि यदा कार्यं कर्तव्यं तदा संज्ञा क्रियते तर्हि प्रकृतेपि तथैव ह्रस्वनपुंसके प्रातिपदिकस्य इति सूत्रे प्रातिपदिकम् इति वर्तते संज्ञाबोधकं तर्हि कार्यकालं संज्ञापरिभाषम् इति पक्षे किं भवति यदा अस्य सूत्रस्य प्रवृत्तिः कर्तव्या तदानीम् अर्थवत् इति सूत्रम् अत्र आगच्छति अनेन एकवाक्यता पन्नं भवति अर्थवत् इति सूत्रम् ह्रस्वनपुंसके प्रातिपदिकस्य इति शास्त्रेण तर्हि अस्यां स्थितौ प्रत्ययलोपस्तु जातः तर्हि प्रत्ययलोपे प्रत्ययलक्षणम् इत्यनेन पुनः क्षन्तव्यः अत्र अस्यां स्थितौ एकारे परादिवद्भावेन प्रत्ययत्वमस्ति इति कृत्वा अर्थवत् इत्यत्र प्रत्ययपरियुदासः अस्ति तर्हि प्रातिपदिकसंज्ञा न भविष्यति प्रातिपदिकत्वाभावात् ह्रस्वात् नहीं प्रत्ययपरियुदास अपि प्रत्यान्तत्वमपि आनेतुं शक्यते प्रत्ययत्वमपि आनेतुं शक्यते इदानीं किमस्ति एकादेशस्य यः परस्थाने